பார்வதீபதயே ஹர மகாதேவ. தென்னாடுடைய சிவனே போற்றி, எந்நாட்டவர்க்கும் இறைவா போற்றி. குருர் பிரம்மா குருர் விஷ்ணு குருர் தேவோ மகேஸ்வரः குருர் சாட்சாத் பரம் பிரம்ம தஸ்மை ஸ்ரீ குரவே நமः. குரவே சர்வலோகானாம் விஷஜே பவரோகிணாம் நிதயே சர்வ வித்யானாம் தட்சிணாமூர்த்தயே நமः. சதாசிவசமாரம்பாம் ஸ்ரீகண்டாச்சாரிய மத்தியமாம் அஸ்மத் ஆச்சாரிய பர்யந்தாம் வந்தே குரு பரம்பராம். ஸ்ரீமத்தேசிக பாதேभ्यः சசக்திभ्यो நமோ நமः. சதா சிஷ்டாத்மசித்வ்யக்தி காரணேभ्यो நமோ நமः. विशेष दिनं वर्तते अद्य अधुना. यतः अस्माकं पाठशालायां बहुविषयाणाम् आविष्करणाय बहुविध प्रयत्नः क्रियते, अनुष्ठीयते. तेषाम् अनुष्ठानाय मार्गाः अपि दत्ताः वर्तन्ते. तेषु मार्गेषु अन्यतमः कश्चन मार्गः अधुना अनुष्ठीयते. कोऽयं मार्गः इत्युक्ते, अधुनान्तनकाले सर्वेषां न केवलं शिवाचार्याणाम् अथवा ब्राह्मणानाम् इतरेषाम् अपि तु सर्वेषामपि जनानां संस्कृतज्ञानम् आवश्यकं वर्तते. न केवलं केषां चन पुरुषाणां मनसि एवं चिन्ता वर्तते, संस्कृत भाषा इत्युक्ते केवलं ब्राह्मण भाषा एव. ब्राह्मण भाषा, ब्राह्मण जनैः या भाषा भाष्यते तस्याः भाषायाः नाम संस्कृत भाषा. संस्कृत भाषा इत्युक्ते केवलं सर्वेषाम् अभिप्रायः प्रायेण इदं वर्तते, अयं च वर्तते इति. संस्कृत भाषा इत्युक्ते ब्राह्मण भाषा, वेद भाषा, आगम भाषा, पूजा भाषा इत्यपि वर्तते एव. परन्तु तत् सत्यं न. सर्वैरपि भाषितुं शक्यते इति काचन भाषा वर्तते इत्युक्ते सा भाषा संस्कृत भाषा एव. उदाहरणार्थम् अहं वच्मि. वयं सर्वे कुत्र स्मः? तमिळ्नाडु देशे स्मः. अस्माकं प्रधान भाषा का वर्तते इत्युक्ते तमिळ् भाषा, द्राविड भाषा वर्तते. केरला देशे कश्चन वर्तते इत्युक्ते तस्य कृते का भाषा प्रथमा भवितुम् अर्हति इत्युक्ते मलयाळ भाषा प्रथमतया भवितुम्. मलयाळ भाषी देशीयः. एवमेव कर्णाटका देशे, एवम् आन्ध्रा देशे, एवं सर्वत्र. ओडिशा देशे पूरी जगन्नाथ प्रदेशे अस्मिन् स्थले कश्चन वसति इत्युक्ते तस्य कृते या भाषा मुख्यतमा प्रथमा वर्तते इत्युक्ते ओडिसा भाषा, प्रान्तीय भाषा एव. परन्तु संस्कृत भाषा कुत्रस्थानां देशीयानां कृते इत्युक्ते तस्य उत्तरं आयाति. विश्वे तावत् ये ये वसन्ति तेषां सर्वेषामपि सामान्यतया का भाषा वर्तते, एका भाषा वर्तते इत्युक्ते सा भाषा संस्कृत भाषा. अतः संस्कृत भाषा न केवलं कस्यचित् वर्णयुक्तस्य इति कथा कथनं तावत् व्यर्थमेव इति मम अभिप्रायः. केवलं कालयापनार्थमेव इदं भाषणं संस्कृत भाषा इति, ब्राह्मण भाषा, दैव भाषा, वेद भाषा इति कथनं व्यर्थ भाषणं, किमपि प्रयोजनं नास्ति. परन्तु संस्कृत भाषा सर्वेषां कृते विहिता वर्तते. सर्वैरपि भाषितुं शक्यते एव. अस्माकं यथा अहं मद्रपुरी संस्कृत कलाशालायाम् अपठं तदा प्रांशुपालाः आसन्. एते महान्तः
NVD महोदयाः इति देवी प्रसाद शर्माणः इति तैः असकृत उक्तं वर्तते संस्कृतभाषा अधुना एव तत्र क्षीणभाषा इव भाति परन्तु पूर्वकाले सर्वैरपि संस्कृतभाषया एव व्यवहारः कृतः आर्द्रतः वर्तते कश्चन संस्कृतभाषायां निपुणता अतीव वर्तते इति मनसि विचिन्त्य काष्ठविक्रयिणी इत्युक्ते ज्ञायते किं काष्ठानि स्वीकृत्य शिरसि आरोप्य येषां केषां येभ्यः यः कोऽपि वाञ्छति किम् इति वदन्नेव मार्गे गच्छति सा काचन स्त्री तस्याः व्यापारः इत्युक्ते कर्म तावत् विक्रयिणी काष्ठविक्रयणार्थं काचन स्त्री काष्ठानि शिरसि आरोप्य केषाम् अपेक्षते के इच्छन्ति आगत्य अत्र पृच्छन्तु अहं दास्यामि अहं ददामि इति उच्चैः वदन् एव मार्गे गच्छन्ती एव आसीत् तदा कश्चन संस्कृतभाषा सम्यक् न जानाति परन्तु संस्कृतं जानाति कश्चन ताम् आहूय भूरिभार पराक्रान्ता बाधति स्कन्ध एषते इति अकथयत् इति सः अपृच्छत् तां स्त्रियं प्रति किम् अपृच्छत् भूरि इत्युक्ते खादनभूरि इति न भूरि इत्युक्ते अत्यधिक भारः भूरि अधिकस्य प्रयोगार्थं भूरि इति उच्यते भारः इत्युक्ते भारः इति ज्ञायते किल भारः अत्यधिक भारः आक्रान्ता तेन पीडिता भवति स्कन्दः इति हस्तात् स्वीकृत्य शिरसि स्थाप्य एवमेव कृत्वा कस्य अपेक्षते इति वदन्ति एव गच्छसि त्वं तेन भूरिभार्य पराक्रान्ता आक्रान्ता पीडिता स्कन्दः तव स्कन्धः नैव बाधति इति सः अपृच्छत् सा स्त्री उत्तरम् अवदत् किम् अवदत् इत्युक्ते ज्ञायते किम् न तथा बाधते भारः यथा बाधते इति अकथयत् तस्य अर्थः कः इत्युक्ते काष्ठभारः मां नैव बाधते परन्तु भवान् बाधते इति वक्तव्यं तत् स्थाने बाधति इति कथयति किल तदेव मम अतीव बाधते इति सा अकथयत् भूरिभार बाधति स्कन्ध एषते न तथा बाधते भारः परन्तु यथा बाधते इति तद्वत् काष्ठविक्रयिणी अपि संस्कृतभाषया एव व्यवहारः कृतः इति ज्ञायते अतः संस्कृतज्ञानम् अहं निश्चयेन एतद् वक्तुम् अहम् अभिलषामि परन्तु नैव बिभेमि किम् इत्युक्ते एकां भाषाम् अधिकृत्य वक्तव्यम् अभिप्रायः दातव्यः अभिप्रायः वक्तव्यः इत्युक्ते तस्याः भाषायाः सम्पूर्णतया अध्ययनं कर्तव्यम् उदाहरणार्थम् अत्र वेदगणपाठिनः अत्र विराजन्ते एते सम्यक् संस्कृतमपि जानन्ति द्राविडभाषा अपि जानन्ति परन्तु तस्य देश कर्णाटके किल प्रान्तीयभाषा कर्णाटकमपि एते सम्यक् जानन्ति अहं कर्णाटकभाषाम् अधिकृत्य मदीयभाषणम् इत्युक्ते प्रथमं कर्णाटकभाषा कीदृशी वर्तते तस्य गुणाः के तस्याः भाषायाः महत्त्वं किं वर्तते कर्णाटकभाषायां ग्रन्थाः कतिविधाः आसन् सन्ति कीदृशाः ग्रन्थाः तस्य व्याकरणं कीदृशं वर्तते इति सर्वमपि ज्ञात्वा तदनन्तरम् अन्यया भाषया सह मेलनं कर्तव्यम् अहं कर्णाटकभाषाम् अधिकृत्य क्लेशोऽपि अहं न जानामि
परन्तु कर्णाटकभाषा तावत् अतीव मुख्यतमा इति कथनमपि असत्यमेव। परन्तु कर्णाटकभाषा नैव साधुभाषा इति अपि कथनमपि तदपेक्षया व्यर्थः एव। अतः एकां भाषां वा एकं विषयं वा तोलनं प्रति तोरणं कर्तुम् इच्छति इत्युक्ते तत् सम्बद्ध भाषायाः सम्पूर्णतया अध्ययनम् अथवा सम्बद्ध भाषयोः द्वयोः अपि सम्पूर्णं कर्तव्यम्। इदा उदाहरणार्थम् अहं वदामि, रामः कीदृशः इति उदाहरणं वदामि। सिंहः जायते किल, सिंहः मृगाधिपतिः सिंहः इति। सिंहम् अधिकृत्य किमपि न जानाति भवान्। कीदृशः सिंहः, कुत्र वसति, कुत्र वर्तते, तस्य गुणः कः इति किमपि न जानाति। परन्तु एकं पुरुषम् अधिकृत्य सः सिंह इव भाषते, सिंह इव गर्जनं करोति इति कथं वक्तुं पारयति भवान्? नैव। तद् उल्लङ्घ्य यदि भाष्यते, भवतां भाषणे विश्वासः अस्ति किम्? भवतां भाषणे सत्यम् अस्ति किम्? नैव। अतः सः सिंह इव भाषते इति वक्तव्यम् इत्युक्ते प्रथमं सिंहं प्रति ज्ञानं प्रापणीयम्। सिंहः कः, तस्य गर्जनं कीदृशं, तस्य गुणः कः इति सर्वमपि ज्ञानं सम्पाद्य एव तद्गुणं मनसि निधाय, ओ तद्गर्जनवत् तस्य भाषणं वर्तते, अतः तस्य भाषणं सिंहभाषणमिव भवति इति वक्तुं शक्यते। अधुनान्तनकाले समस्यायाः मूलकारणम् इदमेव। किमपि ज्ञानसम्पादनम् अकृत्वा तोलनं लघुतया क्रियते। किमपि यस्मिन् कस्मिन्नपि क्षेत्रे वा भवतु, शैवक्षेत्रे वा भवतु, द्राविडयागः इत्यस्मिन् विषये वा भवतु, किमपि वा भवतु, किमपि ज्ञानम् आन्तं नैव सम्पाद्यते। किमर्थं सम्पादनीयम् इत्युक्ते अस्माकं पूर्वजैः सम्पूर्णज्ञानं प्राप्य एव विमर्शः कृतः। सुब्रह्मण्य भारतीयार् इति उच्यते। सः द्राविडभाषायाम् अतीव गानानि रचितानि एतैः, परन्तु एते महान्तः संस्कृतज्ञाः, महान्तः काशी वाराणसी विश्वविद्यालये संस्कृतज्ञानं प्राप्तवन्तः। तद्वत् सर्वेपि कंबर् रामायणस्य द्राविडभाषायां सः द्राविडभाषया सः लिखितवान् किल, सः संस्कृतज्ञानम् अतीव वर्तते। यतः वाल्मीकि रामायणतः ज्ञानं प्राप्य एव अहं कंबरामायणम् अहं लिखितुम् उद्युक्तोऽस्मि इति असकृत् तैः उच्यते। परन्तु यस्मिन् विषये सम्पूर्णतया ज्ञानं प्राप्नुमः वयम्, अन्यस्मिन् विषयेपि तत्र दोषः नैव अस्माकं पुरतः नैव आगच्छति। यतः तस्य सम्पूर्णज्ञानेन तस्य महत्त्वं, तस्य रमणीयतामेव अनुभवामः। एते गुणाः अस्माकं पूर्वजानाम् आसीत्, गुणाः आसन्, परन्तु अधुनान्तनकाले अयञ्च गुणः त्यक्तः वर्तते। परन्तु अयञ्च गुणः प्रथमं यः निर्णायकस्थाने वर्तते तेभ्यः अतीव अयञ्च गुणः वर्तनीयः, परन्तु प्रायेण नैव स्यात्। अत एव कोलाहलः जायमानः एव वर्तते अधुनान्तनकाले। भवतु नाम अन्याः विषयाः त्यजतु सर्वम्। अधुना अतः अस्माकम् श्री अय्यामनि शिवाचार्य सिद्धान्त शैवागम वेद शास्त्रज्ञान पाठशालायां ये छात्राः पठन्तः सन्ति, तेषां विद्यार्थिनां संस्कृत ज्ञान अभिवर्धनाय, संस्कृत रुचि संपादनाय बहवः मार्गाः आदृताः वर्तन्ते। तेषु मार्गेषु अन्यतमः उचितः कश्चन मार्गः इत्युक्ते नाटकम् इति कश्चन मार्गः वर्तते।
प्रायेण स्वतन्त्रात् पूर्वं स्वतन्त्रनिष्ठ विषयः सर्वाः अपि नाटकरीत्या एव आविष्कृतः। अतः तद्वत् एकस्य विषयस्य प्रसरणं कर्तव्यम् इत्युक्ते बहवः मार्गाः वर्तन्ते। तत्र नाटकमार्गः इति कश्चन मार्गः अतीव रमणीयः एव वर्तते। यदि नाटकद्वारा कस्यचित् विषयस्य प्रस्तुतिः क्रियते चेत् तर्हि शीघ्रतया सर्वान् जनान् प्रति अयञ्च विषयः गच्छत्येव इत्यत्र नास्ति संशीतिः। अतः तादृश महत्त्वं वर्तते नाटकेषु। अत एव कालिदासैः काव्येषु नाटकं रम्यं तत्र रम्या शकुन्तला इति उच्यते वर्ण्यते पंडितैः। अतः नाटकद्वारा संस्कृतभाषणं वर्धनीयं सम्पादनीयं रुचिः सम्पादनीया इति मनसि निधाय प्रतिमासान्ते आङ्ग्लव्यवहारम् आश्रित्य प्रतिमासान्ते अन्तिमदिने अस्मात् दिनात् प्रभृति अस्मात् मासात् प्रभृति यथा पूर्णिमायाम् अमावास्यायाम् भाषणस्पर्धा प्रचलिष्यति तद्वत् प्रतिमासान्ते आगामिनि प्रतिमासान्ते अन्तिमदिने माध्याह्ने काले संस्कृतनाटकमपि अत्र नाटकमपि कर्तव्यम् इति भगवता पंडितानाम् आचार्याणां गुरूणां च आशिषा एवञ्च कार्यक्रमः प्रकल्पितः वर्तते। एवं तत्र नाटके तावत् पञ्च भागभागिनः सन्ति। ईशानपक्षः पञ्चपक्षाः सन्ति। ईशानपक्षः, तत्पुरुषपक्षः, अघोरपक्षः, वामदेवपक्षः, सद्योजातपक्षः। एकस्मिन् पक्षे प्रायेण षड्वा सप्त छात्राः अथवा पञ्च छात्राः वर्तन्ते। एकैकोऽपि पक्षः अपि स्वकीयमेव शीर्षकं स्वीकृत्य तस्मिन् शीर्षके पात्राणि अपि सज्जीकृत्य तैरपि तेषु पात्रेषु अभिनयनं कर्तुम् अत्र आगताः सन्ति। अतः तदर्थं विद्यार्थिनां कृते करतालं कर्तव्यम् इति अहं कथयामि। एतादृश नाटककार्यक्रमस्य प्रधान अध्यक्षभूताः विराजन्ते अस्माकं वेद अध्यापकाः। तत्र ब्रह्मश्री तत्र भवन्तः महान्तः गणपाटिनः श्री राघव भट्ट महोदयाः अत्र विराजन्ते। एते तानपि आगच्छतु रसास्वादं कुर्वन्तु इति सविनयं प्रार्थयामहे। तदनन्तरम् अस्माकम् आगम अध्यक्षाः वर्तन्ते। आगम तत्र सुरेश महान्तः ते अपि प्रीत्या सख्यन्तु इति प्रार्थये। इदानीं तत्र प्रथमं तत्र के तावत् प्रथमतया नाटकं कर्तुं युक्ताः भवन्ति इति इत्यर्थं चयनं कृतं वर्तते। तस्मिन् चयने प्रथमपक्षः तत्पुरुषपक्षः एव आगच्छति। अतः अत्र आगत्य कश्चन पक्षस्य नाम वक्तव्यं, तदनन्तरं स्वीकृतविषयं प्रति वक्तव्यम्, अन्ते एव स्वीकृतविषयः अयम्, अस्मिन् विषये एव नाटकं भवति इति उक्त्वा तदन अभिनयः कर्तव्यः। तदनन्तरं समाप्ति अनन्तरं तत्पात्रं सः आचरितवान् इति उक्त्वा तदनन्तरं धन्यवादं समर्प्य तत्र गच्छन्तु इति प्रार्थ्यते। भवतु नाम अभिलषामि द्रष्टुम्।